मौनव्याघा प्रकटित परब्रह्मतत्त्वं युवानम्। वर्षिष्ठान्ते वसदृषिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलित चिन्मुद्रमानन्दमूर्तिं स्वात्मारामं मुदितवदनं दक्षिणामूर्तिमीडे। वटविटपि समीपे भूमिभागे निषण्णं सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरण दुःखच्छेददक्षं नमामि। चित्रं वटतरोर्मूले वृद्धाः शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्याना शिष्यास्तु उच्छिन्न संशयाः। निधये सर्वविद्यानां भिषजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः। ॐ नमः प्रणवार्धाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। चिद्घनाय महेशाय वटमूलनिवासिने सच्चिदानन्दरूपाय दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। इति श्रीदक्षिणामूर्तिस्तोत्रम् सम्पूर्णम्। ॐ श्री दक्षिणामूर्त्याष्टकम्। विश्वं दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया। यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। बीजस्यान्तरिवाङ्कुरो जगदिदं प्राज्ञिर्विकल्पं पुनः मायाकल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् मायावीव विजृम्भयत्यपि महा योगीव यत्स्वेच्छया तस्मै श्रीगुरुमूर्तये। नम इदं श्रीदक्षिणामूर्तये। यस्यैव स्फुरणं सदात्मकमसत्कल्पार्धगं भासते साक्षात्तत्त्वमसीति वेदवचसायो बोधयत्याश्रितान्। यत्साक्षात्करणाद्भवेन्न पुनरावृत्तिर्भवाम्भोनिधौ तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। नानाचिद्रघटोदरस्थितमहा दीपप्रभाभास्वरं ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिः स्पन्दते। जानामीति तमेव भान्तमनुभात्ये तत्समस्तं जगत् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः। स्त्रीबालान्धजडो पमास्त्वहमिति भ्रान्ता भृशं वादिनः। मायासिक्तिविलासकल्पितमहा व्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। राहुग्रस्तदिवाकरेन्द्रुसदृशो मायासमाच्छादनात् सन्मात्रः करणोपसंहरणतो यो भूत्सुषुप्तः पुमान्। प्रागस्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तास्वनुवर्तमानमहमित्यन्तः स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजता यो मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राध्यात्मना भेदतः। स्वप्ने जाग्रति वा य एष पुरुषो। मायापरिभ्रामितः। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। भूरम्भांस्यनलो नीलोऽम्बरमहर्नाधो हिमांसुः पुमान् इत्याभाति चराचरात्मकमिदं यस्यैव मूर्त्याष्टकम्। नान्यत् किञ्चन विद्यते विमृशतां यस्मात् परस्माद्विभोः। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिंस्तवे तेनास्य श्रवणाददर्थ मननाध्यानाच्च सङ्कीर्तनात् सर्वात्मत्वमहाविभूतिसहितं स्यादीश्वरत्वं स्वतः सिद्ध्येतत्पुनरष्टधा परिणतं चैश्वर्यमव्याहतम्। इति श्रीदक्षिणामूर्त्याष्टकं सम्पूर्णम्। पशूनां पतिं पापनाशं परेशं गजेन्द्रस्य कृत्तिं वशानं वरेण्यं जटाजूटमध्ये स्फुरद्गाङ्गवारिं महादेवमेकं स्मरामि। महेशं सुरेशं सुरारातिनाशं विभुं विश्वनाथं विभूत्यङ्गभूषं विरूपाक्षमिन्द्वर्कवह्नित्रिनेत्रं सदानन्दमीडे प्रभुं पञ्चवक्त्रं गिरीशं गणेशं गले नीलवर्णं गवेन्द्राधिरूढं गुणातीतरूपं भवं भास्वरं भस्मनाभूषिताङ्गं भवानीकलत्रं भजे पञ्चवक्त्रम्। शिवाकान्तशम्भो शशाङ्कार्धमौळे महेशानसूलिल् जटाजूटधारिन् त्वमेको जगद्व्यापको विश्वरूपः प्रसीद प्रसीद प्रभो पूर्णरूपः। परात्मानमेकं जगद्बीजमाद्यं निरीहं निराकारमोङ्कारवेद्यं यतो जायते पाल्यते येन विश्वं। तमीशं भजे लीयते यत्र विश्वम्। न भूमिर्न चापो न वह्निर्न वायुः न काचाशमास्ते न तन्द्रा न निद्रा। न चोष्णं न शीतं न देशो न वेशो न यस्यास्ति मूर्ति स्तिमूर्तिं तमीडे। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनं। नमस्ते नमस्ते विभो विश्वमूर्ते नमस्ते नमस्ते चिदानन्दमूर्ते। नमस्ते नमस्ते तपोयोगगम्य नमस्ते नमस्ते श्रुतिज्ञानगम्य। प्रभो शूलपाणे विभो विश्वनाथ महादेव शंभो महेश त्रिनेत्र। शिवाकान्त शान्त स्मरारे पुरारे त्वधन्यो वरेण्यो न मान्यो न गण्यः। शंभो महेश करुणामय शूलपाणे गौरीपते पशुपाशनासिन्। काशीपते करुणया जगदेतदेकस्त्वं हंसि पासि विदधासि महेश्वरोऽसि। त्वत्तो जगद्भवति देवभव स्मरारे त्वय्येव तिष्ठति जगन्मृड विश्वनाथ। त्वय्येव गच्छति लयं जगदेतदेश। लिंगात्मके हर चराचर विश्वरूपिन्। इति श्रीमत्परमहंस परिव्राजकाचार्य श्रीमच्छङ्कराचार्य विरचितं वेदसार शिवं स्तोत्रं सम्पूर्णम्। ऋषय ऊचुः कथं संकल्पसिद्धिः स्याद्वेदव्यास कलौ युगे। धर्मार्थकाममोक्षाणां साधनं किमुदाहृतम्। व्यास उवाच शृण्वन्तो ऋषयः सर्वे शीघ्रं संकल्पसाधनम्। सकृदुच्चारमात्रेण भोगमोक्षप्रदायकम्। गौरी शृङ्गे हिमवतः कल्पवृक्षोपशोभितम्। दीप्ते दिव्यमहारत्न हेममण्डपमध्यगम्। रत्नसिंहासनासीनं प्रसन्नं परमेश्वरम्। मन्दस्मितमुखाम्भोजं शङ्करं प्राह पार्वती। श्रीदेव्युवाच देवदेव महादेव लोकशङ्कर शङ्कर। मन्त्रजालानि सर्वाणि यन्त्रजालानि कृत्स्नशः। तन्त्रजालान्यनेकानि मया तत्त्वश्रुतानि वै। इदानीं द्रष्टुमिच्छामि विशेषेण महीतलम्। इत्युद्दीरितमाकर्ण्य पार्वत्या परमेश्वरः करेणामृज्य सन्तोषात् पार्वतीं प्रत्यभाषत। मयेदानीं त्वया सार्धं वृषमारोह्य गम्यते। इत्युक्त्वा वृषमारुह्य पार्वत्या सह शङ्करः ययौ भूमण्डलं द्रष्टुं गौर्याश्चित्राणि दर्शयन्। क्वचिद्विन्ध्याचलप्रान्ते महारण्ये सुदुर्गमे। तत्र व्याहर्तुमायान्तं भिल्लं परशुधारिणं वध्यमानं महाव्याघ्रं नखदंश्राभिरावृतम्। अतीव चित्रचारित्र्यं वज्रकायसमायुतम् अप्रयत्नमनाय समखिन्नं सुखमास्थितम्। पलायं तं मृगं पश्चाद्व्याघ्रो भीत्या पलायितः। एतदाश्चर्यमालोक्य पार्वती प्राह शङ्करम्। श्रीपार्वत्युवाच किमाश्चर्यं किमाश्चर्यम् अग्रे शम्भो निरीक्ष्यताम्। इत्युक्तः सततः शम्भो दृष्ट्या प्राह पुराणवित्। श्रीशङ्कर उवाच गौरी वक्ष्यामि ते चित्रमवाङ्मानसगोचरम्। अदृष्टपूर्वमस्माभिर्नास्ति किञ्चिन्न कुत्रचित्। मया सम्यक् समासेन वक्ष्यते शृणु पार्वती। अयं दूरश्रवा नाम भिल्लः परमधार्मिकः। समित्कुशप्रसूनानि कन्दमूलफलादिकं प्रत्यहं विपिनं गत्वा समादाय प्रयासतः। प्रिये पूर्वं मुनीन्द्रेभ्यः प्रयच्छति न वाञ्छति। तेऽपि तस्मिन्नपि दयां कुर्वते सर्वमौनिनः। दलादनो महायोगी वसन्नेव निजाश्रमे। कदाचिदस्मरत्सिद्धं दत्तात्रेयं दिगम्बरम्। दत्तात्रेयस्मतृगामी चेतिहासं परीक्षितुं। तत्क्षणात् सोऽपि योगीन्द्रो दत्तात्रेयसमुत्थितः। तं दृष्ट्वाश्चर्यतोषाभ्यां दलादनमहामुनिः सम्पूज्याग्रे निषीदन्तं दत्तात्रेयमुवाच तम्। मयोपहूतः सम्प्राप्तो दत्तात्रेय महामुने। स्मतृगामी त्वमित्येतत् किं वदन्तीं परीक्षितुम्। मयाद्य संस्मृतोऽसि त्वमपराधं क्षमस्व मे। दत्तात्रेयो मुनिं प्राह मम प्रकृतिरीदृशी। अभक्त्या वा सुभक्त्या वा यस्मरेन्नामनन्यधेः। तदानीं तमुपागम्य ददामि तदभीप्सितम्। दत्तात्रेयो मुनिं प्राह दलादनमुनीश्वरम्। युदिष्टं तद्वृणीष्वत्वं यत्प्राप्तोऽहं त्वया स्मृतः। दत्तात्रेयं मुनिं प्राह मया किमपि नोच्यते। क्वचित्ते यत् यत्स्थितं तन्मे प्रयच्छ मुनिपुङ्गव। श्रीदत्तात्रेय उवाच। ममास्ति वज्रकवचं गृहाणेत्यवदन्मुनिं। तथेत्यङ्गीकृतवते दलादमुनये मुनिः। स्ववज्रकवचं प्राह ऋषिच्छन्दः पुरःसरं। न्यासं ध्यानं फलं तत्र प्रयोजनमशेषतः। अस्य श्रीदत्तात्रेयवज्रकवचस्तोत्रमन्त्रस्य किरातरूपी महारुद्रऋषिः। अनुष्टुप्छन्दः। श्रीदत्तात्रेयो देवता। द्राम्बीजम्। आं शक्तिः। क्रौं कीलकम्। ॐ आत्मने नमः। ॐ द्रीं मनसे नमः। ॐ आं द्रीं श्रीं सौः। ॐ क्लां क्लीं क्लूं क्लैं क्लौं क्लः। श्रीदत्तात्रेय प्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः। ॐ द्रामङ्गुष्ठाभ्यां नमः। ॐ द्रीं तज्जनीभ्यां नमः। ॐ द्रूं मध्यमाभ्यां नमः। ॐ द्रैं अनामिकाभ्यां नमः। ॐ द्रौं कनिष्ठिकाभ्यां नमः। ॐ द्र करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ द्रां हृदयाय नमः। ॐ द्रीं शिरसे स्वाहा। ॐ द्रूं शिखायै वषट्। ॐ द्रैं कवचाय हुं। ॐ द्रौं नेत्रत्रयाय वौषट्। ॐ द्रः अस्त्राय फट्। ॐ भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। जगदङ्कुरकन्दाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्राचन्द्राय परमात्मने। कदा योगी कदा भोगी कदा नग्नः पिशाचवत्। दत्तात्रेयो हरिः साक्षात् भुक्तिमुक्तिप्रदायकः। वाराणसीपुरस्नायी कोल्हापुरजपादरः। महुरीपुरभीक्षासि सह्यसायी दिगम्बरः। वैडूर्यसदृशस्फूर्तिश्चलत्किञ्चिज्जटाधरः। स्निग्धधावल्ययुक्ताक्षोऽत्यन्तनीलकनीनिकः। भ्रूवक्षश्मश्रुनीलाङ्कः शशाङ्कः सदृशाननः। हासनिश्चितनीहार कण्ठनिश्चितकम्बुकः। मांसलांसो दीर्घबाहु पाणिनिश्चितपल्लवः। विशालपीनवक्षाश्च ताम्रपाणिर्दलोदरः। पृथुलश्रोणिललितो विशालजघनस्थलः। रम्भास्तम्भोपमानोरुजानुपूर्वैकजङ्घकः। गूढगुल्फः कूर्मपृष्ठो लसत्पादोपरिस्थलः। रक्तारविन्दसदृशरमणीयपदाधरः। चर्माम्बरधरो योगी स्मतृगामी क्षणे क्षणे। ज्ञानोपदेशनिरतो विपद्धरणदीक्षितः। समासीन ऋजुकायो हसन्मुखः। वामहस्तेन वरदो दक्षिणेनाभयङ्करः। बालोन्मत्तपिशाचेभिः क्वचिद्युक्तः परीक्षितः। त्यागे भोगे महायोगी नित्यानन्दो निरञ्जनः। सर्वरूपी सर्वदाता सर्वगः सर्वकामदः। भस्मोद्धूलितसर्वाङ्गो महापातकनाशनः। भुक्तिप्रदो मुक्तिदाता जीवन्मुक्तो न संशयः। एवं ध्यात्वानन्यचित्तो मद्वज्रकवचं पठेत्। मामेव पश्यन् सर्वत्र समया सह सञ्चरेत्। दिगम्बरं भस्मसुगन्धलेपनं चक्रं त्रिशूलं डमरुं गदायुधं। पद्मासनं योगिमुनीन्द्रवन्दितं दत्तेति नामस्मरणेन नित्यम्। अथ वज्रकवचम्। दत्तात्रेयः शिरः पातु सहस्राब्जेषु संस्थितः। भालं पात्वानसूयेयश्चन्द्रमण्डलमध्यगः। कोचं मनोमयः पातु हंसं द्विदलपद्मभोः। ज्योतिरूपोक्षिणी पातु पातु शब्दात्मकश्रुति। नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः। जिह्वां वेदात्मकः पातु दन्तोष्ठौ पातु धार्मिकः। कपोलावत्रिभुः पातु पात्वशेषं ममात्मवित्। स्वरात्मा षोडशाराब्जस्थितस्त्वात्मावताद्गलम्। स्कन्धौ चन्द्रानुजः पातु भुजौ पातु कृतादिभुः। चत्रुणी शत्रुजित् पातु पातु वक्षस्थलं हरिः। कादिठान्तद्वादसार पद्मगो मरुदात्मकः। योगेश्वरेश्वरः पातु हृदयं हृदयस्थितः। पार्श्वे हरिः पार्श्ववर्ती पातु पार्श्वस्थितः स्मृतः। हठयोगादियोगज्ञ कुक्षिं पातु कृपानिधिः। डकारादिफकारान्तदशारसरसीरुहे। नाभिस्थले वर्तमानो नाभिं मज्ञात्मकोऽवतु। वह्नितत्त्वमयो योगी रक्षतान्मणिपूरकम्। कटिं कटिस्थ ब्रह्माण्ड वासुदेवात्मकोऽवतु। वकारादिलकारान्ता षट्पत्राम्बुजबोधकः। जलतत्त्वमयो योगी स्वाधिष्ठानं ममावतु। सिद्धासनसमासीन ऊरु सिद्धेश्वरोऽवतु। वादिशान्तचतुष्पत्र सरोरुहनिबोधकः। मूलाधारं महीरूपो रक्षताद्वीर्यनिग्रहे। पृष्ठं च सर्वतः पातु जानुन्यस्तकराम्बुजः। जङ्घे पात्ववधूतेन्द्र पात्वङ्घ्रितीर्थपावनः। सर्वाङ्गं पातु सर्वात्मा रोमाण्यवतु केशवः। चर्म चर्माम्बरः पातु रक्तं भक्तिप्रियोऽवतु। मांसं मांसकरः पातु मज्जां मज्जात्मकोऽवतु। अस्थीनि स्थिरधि पायान्मेधां मेधा प्रपालयेत्। शुक्रं सुखकरः पातु चित्तं पातु दृढाकृतिः। मनोबुद्धिमहङ्कारं हृषीकेशात्मकोऽवतु। कर्मेन्द्रियाणि पात्वेश पातु ज्ञानेन्द्रियाण्यजः। बन्धून्बन्धूत्तम पायाच्छत्रुभ्यः पातु शत्रुजित्। गृहारामधनक्षेत्रपुत्रादीन् शङ्करोऽवतु। भार्यां प्रकृतिवित् पातु पश्वादीन् पातु साङ्गभृत्। प्राणान् पातु प्रधानज्ञो भक्ष्यादीन् पातु भास्करः। सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः। पशून् पशुपति पातु भूतिं भूतेश्वरो मम। प्राच्यां विषहर पातु पात्वाग्नेयां मखात्मकः। यां यां धर्मात्मकः पातु नैऋत्यां सर्ववैरिहृत्। वराहः पातु वारुण्यां वायव्यां प्राणदोऽवतु। कौबेर्यां धनदः पातु पात्वैशान्यां महागुरुः। ऊर्ध्वं पातु महासिद्धः पात्वधस्ताज्जटाधरः। रक्षाहीनं तु यत्स्थानं रक्षत्वादिमुनीश्वरः। करन्यासः। ॐ द्रां अङ्गुष्ठाभ्यां नमः। ॐ द्रीं तज्जनीभ्यां नमः। ॐ द्रूं मध्यमाभ्यां नमः। ॐ द्रैं अनामिकाभ्यां नमः। ॐ द्रौं कनिष्ठिकाभ्यां नमः। ॐ द्रः करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ द्रां हृदयाय नमः। ॐ द्रीं शिरसे स्वाहा। ॐ द्रूं शिखायै वषट्। ॐ द्रैं कवचाय हुम्। ॐ द्रौं नेत्रत्रयाय वौषट्। ॐ द्रः अस्त्राय फट्। ॐ भूर्भुवः सुवरोमिति दिग्विमोकः। एवं शिवेन कथितं हिमवत्सुतायै प्रोक्तं दलादमुनये त्रिसुतेन पूर्वम्। यः कोऽपि वज्रकवचं पठतीह लोके दत्तोपमश्चरति योगिवरश्चिरायुः। इति श्रीरुद्रयामले हिमवत्खण्डे उमामहेश्वरसंवादे श्रीदत्तात्रेयवज्रकवचस्तोत्रम्। मौनव्याख्या प्रकटितपरब्रह्मतत्त्वं युवानं वर्षिष्ठां देवसदृशिगणै रावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्र आनन्दमूर्तिं स्वात्मा रामं मुदितवदनं दक्षिणामूर्तिमीडे। योगीन्द्रहृदयाम्भोजनिषण्णमपवर्गदं नमामि दक्षिणामूर्तिं प्रणवात्मस्वरूपिणी। निटविटपि समीपे भूमिभागे वषण्णं सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरणदुःखच्छेददक्षं नमामि। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रयच्छ स्वाहा। ॐ जूं सः पालय पालय सः जूं। ॐ ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमयद्याप्तदेहाय दक्षिणामूर्तये नमः। विश्वं दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतं वस्यन्नात्मनिमयाय बहिरिवोद्भूतं यथा निद्रया यत्साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये। ॐ नमः प्रणवार्धाय शुद्ध ज्ञानैकमूर्तये निर्मलाय प्रशान्ताय श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां भीषणे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरुगकक्षं चन्द्रचूडं त्रिनेत्रं विधृतविविधभूषं दक्षिणामूर्तिमीडे विधृतविविधभूषं दक्षिणामूर्तिमीढे। वीणां करैः पुस्तकमक्षमालां बिभ्राणमभ्राभगलं वराढ्यं फणीन्द्रकक्ष्यं मुनिभिः सुखाध्यै सेव्यं वटादः कृतनीडमीडे। ॐ हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। अनंत संसार समुद्रतारा नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्यसाम्राज्यदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। कवित्ववारासिनिशाकराभ्यां दौर्भाग्यदावाम्बुदमालिकाभ्यां दूरीकृतानम्रविपत्ततिभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। नताययोः श्रीपतितां समीयुः कदाचिदप्यासु दरिद्रवर्याः मुखाच्रवाचस्पतितां हिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। नालीकनीकासपदाहृताभ्यां नानाविमोहादि निवारिकाभ्यां समज्जनाभीष्टततिप्रदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। नृपालिमौलिव्रजरत्नकान्ती सरिद्विराजज्जषकन्यकाभ्यां नृपत्वदाभ्यां नतलोकपङ्कतेः नमो नमः श्री गुरुपादुकाभ्याम्। पापान्धकारार्क परम्पराभ्यां तापत्रयाहीन्द्र खगेश्वराभ्यां जाड्याब्धिसंशोषणावाडवाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। शमादिषट्करपदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां रमाधवान्ध्रिस्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। स्वार्चापराणाम् अखिलेष्टदाभ्यां स्वाहा सहायाक्षधुरन्धराभ्यां स्वान्ताच्च भावप्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। कामादिसर्पवज्रगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां द्रुतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां। नमो नमः श्री गुरुपादुकाभ्यां। नमो नमः श्री गुरुपादुकाभ्याम्। सदा शिव सांब सदा शिव सांब सदा शिव सांब शिव सांब सदा शिव सांब सदा शिव सांब सदा शिव सांब शिव। अद्भुत विग्रह अमराधीश्वर गणित गुणगण अमृत शिव आनंदामृताश्रित रक्षकात्मानंद महेश शिव कलाधर इंद्रादि प्रिय सुंदर रूप सुरेश शिवा ईश सुरेश महेश जन प्रिय केशव सेवित पाद शिवा। उरगादि प्रिय भूषण शंकर नरक विनाश नटेश शिवा ऊर्जित दानव नाश परात्परार्जित पाप विनाश शिवा ऋग्वेद श्रुति मौलि विभूषण रविचंद्राग्नि त्रिनेत्र शिवा भूपमनादि प्रपंच विलक्षण ताप निवारण तत्व शिवा। स्वरूपा सर्वबुध प्रिय मंगलमूर्ति महेश शिवा लूताधीश्वर रूप प्रिय शिव वेदांत प्रिय वेद्य शिवा एकानेक स्वरूप विश्वेश्वर योगी हृदि प्रिय वास शिवा ऐश्वर्याश्रय चिन्मय चिद्घन अच्युतनंत महेश शिवा। ओंकार प्रिय उरग विभूषण ह्रींकारादि महेश शिवा औरसलालित अन्तकनाशन गौरी समेत गिरीश शिवा अंबरवास चिदंबर नायक तुम्बुरु नारद सेव्य शिवा आहार प्रियादि गिरीश्वर भोगादि प्रिय पूर्ण शिवा। कमलाक्षार्चित कैलास प्रिय करुणा सागर कान्ति शिवा। खड्गशूल मृगढङ्काध्यायुध विक्रम रूप विश्वेश शिवा। गंगागिरिसुत वल्लभ गुणहित शंकर सर्वजनेश शिवा। घातक भंजन पातक नाशन गौरी समेत गिरीश शिवा। जजाश्रितश्रुतिमौलि विभूषण वेद स्वरूप विश्वेश शिवा। चंड विनाशन सकल जन प्रिय मंडलधीश महेश शिवा। छत्र किरीट सुकुंडल शोभित पुत्र प्रिय भुवनेश शिवा। जन्म जरा मृति नाशन कल्मष रहित ताप विनाश शिवा। झंकाराश्रय भृंगिरिटि प्रिय ओंकारेश महेश शिवा। ज्ञानाज्ञान विनाशक निर्मल दीन जन प्रिय दीप्त शिवा। टंकाद्यायुध धारण सत्वर ह्रींकारैदि सुरेश शिवा। टंक स्वरूप सहकारोत्तम वागीश्वर वरदेश शिवा। डंब विनाशन डिंडिम भूषण अंबरवास सिदीश शिवा। ढम ढम डमरुक धरणी निश्चल दुंधि विनायक सेव्य शिवा। नलिन विलोचन नटन मनोहर कुलभूषण अमृत शिवा। तत्त्वमसीत्यादि वाक्य रूपक नित्यानंद महेश शिवा। जंगम भुवन विलक्षण भावुक मुनिवर सेव्य शिवा। दुःख विनाशन दलित मनोन्मन चंदन लेपित चरण शिवा। धरणीधर शुभ धवल विभास्वर धनदादि प्रियदान शिवा। नानामणिगण भूषण निर्गुण नटन जन प्रिय नाट्य शिवा। पन्नगभूषण पार्वती नायक परमानंद परेश शिवा। फाल विलोचन भानुकोटि प्रभ हालाहलधर अमृत शिवा। बंध विनाशन बृहदीशामर स्कंदादि प्रिय कनक शिवा। भस्म विलेपन भव भयनाशन विस्मय रूप विश्वेश शिवा। मदनाशन मधुपान प्रिय मंदर पर्वतवास शिवा। यति जन हृदय निवासित ईश्वर विधि विष्णुवादि सुरेश शिवा। रामेश्वर रमणीय मुखाम्बुज सोमेश्वर सुकृतेश शिवा। लंकाधीश्वर सुरगण सेवित लावण्यामृत लसित शिवा। वरदाभयकर वासुकि भूषण वनमालीदि विभूष शिवा। शांति स्वरूप जगत्रय चिन्मय कांतिमती प्रिय कनक शिवा। षण्मुख जनक सुरेन्द्र मुनि प्रिय षाड्गुण्यादि समेत शिवा। संसारार्णवनाशन शाश्वत साधु हृदि प्रिय वास शिवा। पुरुषोत्तमाद्वैतामृत पूर्ण मुरारि सुसेव्य शिवा। लालित भक्त जनेश निजेश्वर काटि नटेश्वर काम शिवा। क्षररूपादि प्रियान्वित सुंदर साक्षि जगन्त्रय स्वामी शिवा। सांब सदा शिव सांब सदा शिव सांब सदा शिव सांब शिवा। सांब सदा शिव सांब सदा शिव सांब सदा शिव सांब शिवा। साम्ब सदा शिव साम्ब सदा शिव साम्ब सदा शिव साम्ब शिव साम्ब सदा शिव साम्ब सदा शिव साम्ब सदा शिव साम्ब शिव।